పుంగనూరు శ్రీ ప్రసన్న పార్వతీదేవి సోమేశ్వర స్వామి బ్రహ్మోత్సవాలు 7/4/2025 సోమవారం రాత్రి ఉయ్యాల సేవ యాలివాహన రథోత్సవం. परायणे धूर्वारोहन्त पुष्पिणीः राश्च पुण्डरीकाणि समुद्रस्य गृहायमे अलङ्करणार्थम् अक्षतान् समर्पयामि. हिरण्यरूपस्य हिरण्यसन्दकपर्णवाच्येद् हिरण्यवर्णः हिरण्ययात्पारियोने निसज्य हिरण्यघाताधर्जन्नमस्मै. स्वर्णाभरणार्थम् पुष्पाणिं पूजयामि. माल्यां सगन्धीनि मालत्याधीन च प्रभं मया हृतानि पूजत्तं प्रतगृह्यतां करधीरेज्याजुकुसुमै वकुडैश्चम्पकैस्ततं शतपत्रिश्च कल्हारै अर्चयामि परमेश्वरं पुष्पमालिकं समर्पयामि. ॐ शिवाय नमः, ॐ महेश्वराय नमः, ॐ शम्भवे नमः, ॐ पिनाकिने नमः, ॐ शशिशेखराय नमः, ॐ वामदेवाय नमः, ॐ विरूपाक्षाय नमः, कवर्धने नमः, ॐ नीललोहिताय नमः, ॐ शङ्कराय नमः, शूलपाणगे नमः, ॐ काञ्ची नमः, ॐ काञ्चमत्यै नमः, ॐ अभिरामाय नमः, मनोरमाय नमः, शोभाय नमः, विरूपाय नमः, विदुराय नमः, ॐ रमणीयाय नमः, रतिप्रियाय नमः, महालक्ष्मी नमः, महाशक्ति नमः, महादेवस्वरूपिण्ये नमः, ॐ आनन्दकन्दायै नमः, विजयाय नमः, विश्वेश्वर्ये नमः, विश्वरूपिण्ये नमः, ॐ अनुरूपाय नमः, महारूपाय नमः, भूतेश्वर्ये नमः, भुवनेश्वर्ये नमः, चैतन्यस्वरूपिण्ये नमः, नित्याय नमः, नित्यानित्यस्वरूपिण्ये नमः, सिन्धुररागरक्ताङ्गे नमः, त्रिनेत्राय नमः, त्रिगुणात्मिकाय नमः, खीर्वाड्ये नमः, खीर्वाड्ये नमः, घोर्ये नमः, गिरीष्ठाय नमः, गिरिशाङ्घनाय नमः, सर्वाङ्गसुन्दर्ये नमः, सर्वलावण्याय नमः, चतुराङ्गे नमः, चतुर्बाहवे नमः, चतुराय नमः, चारहासिन्ये नमः, सर्वदाय नमः, सर्वधनन्ये नमः, सर्वात्माय नमः.